षडाननं चन्दनलेपिताङ्गं महामतिं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपद्ये। जाज्वल्यमानं सुरवृन्दवन्द्यं कुमारधारतटमन्दिरस्थं कन्दर्परूपं कमनीयगात्रं ब्रह्मण्यदेवं शरणं प्रपद्ये। द्विषड्भुजं द्वादशदिव्यनेत्रं त्रयेतनुं शूलमसिं दधानं शेषावतारं कमनीयरूपं ब्रह्मण्यदेवं शरणं प्रपद्ये। सुरारिघोराहवशोभमानं सुरोत्तमं शक्तिधरं कुमारं सुधारशक्त्यायुधशोभिहस्तं ब्रह्मण्यदेवं शरणं प्रपद्ये। इष्टार्थसिद्धिप्रदमीशपुत्रं इष्टान्नदं भूसुरकामधेनुं गजोद्भवं सर्वजनानुकूलं ब्रह्मण्यदेवं शरणं प्रपद्ये। यश्लोकपञ्चकमिदं पठतीह भक्त्या ब्रह्मण्यदेव विनिवेशितमानसः सन् प्राप्नोति भोगमखिलं भुवि यद्यदिष्टम् अन्ते स गच्छति मुदा गुहसाम्यमेव।